लक्ष्मीमावाहयामि स्थापयामि पूजयामि। वाग्देवी च विद्महे ब्रह्मपत्नी च धीमहि तन्नो वाणी प्रचोदयात्। ओम भोः महासरस्वतीमावाहयामि स्थापयामि पूजयामि। ओम महाकाली महालक्ष्मी महासरस्वती नमः। ध्यायामि ध्यानं समर्पयामि आवाहयामि रक्तसिंहासनं समर्पयामि। ओम सर्वमंगलमांगल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यंबके गौरी नारायणे नमोस्तुते। ओम देवी शैलपुत्र्यै नमः। ओम भोः शैलपुत्रीमावाहयामि। ओम भुवः शैलपुत्रीमावाहयामि। ओम स्वः शैलपुत्रीमावाहयामि स्थापयामि पूजयामि अभिमुखे करोमि। हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजाम् चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां महावह जातवेदो लक्ष्मीमनपगामिनीम् यस्यां हिरण्यं विन्देयङ्गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनाथप्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मा देवी जुषताम् कांसोऽस्मितां हिरण्यप्राकारमार्गाम्। श्री महाकाली महालक्ष्मी महासरस्वती देवी शैलपुत्र्यै नमः। पंचामृत स्नानं समर्पयामि। ओम पुनर्शुद्धोदक स्नानं जलं प्रोक्षयामि। ओम स्नानानन्तरे अर्घ्यपाद्य आचमनीयं समर्पयामि। स्नानानन्तरे अर्घ्यपाद्य आचमनीयं समर्पयामि। ओम वस्त्रम् इमं वस्त्राणि वसा वसदो इवो रक्षितो मन्तः कः वः वास्तव विश्वरूपिण्यं विश्वं वक्तुद्रं समर्पयामि। वस्त्रार्थमक्षतां समर्पयामि। आभरणार्थमक्षतां समर्पयामि। यज्ञोपवीतमक्षतां समर्पयामि। हरिद्रकुङ्कुमसिन्दूरां समर्पयामि। परिमलपत्रपुष्पाणि पूजयामि। गन्धं समर्पयामि। अतः पुष्पपूजां च करिष्ये। हरिः ओम। या देवी सर्वभूतेषु शक्तिरूपेण संस्थिताः नमस्तस्यै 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 नमो नमः। पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियम् चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदाराम् ताम् ओम दीपं दर्शयामि। अहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे। ओम भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। सत्यं चैरप्रतिष्ठामि अमृतमस्तु। आदित्यवन्ने तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि नास्ति। ओम श्री महाकाली महालक्ष्मी महासरस्वतीभ्यो नमो नमः। शैलपुत्रिभ्यो नमो नमः। వీక్షక బాంధవులందరూ కూడా ఈ పంచార్తని ఈ రోజు ప్రధాన